एषमो वर्षे आसियान भारत मैत्री रजत जयंती शिखर सम्मेलनात् पूर्वं भारतीय सांस्कृतिक संबंध परिषदा भारतस्य षण्णगरेषु जनानां पुरस्तात् रामायणस्य अभिमञ्चनम् उपस्थापितम्। वाल्मीकेः अप्रतिम प्रतिभायाः विलासभूतं तस्य सशक्त लेखन्याः प्रादुर्भूतं रामायणं न केवलं ऐतिहासिकं महाकाव्यम् एव वर्तते, अपि तु सांप्रतिक संदर्भे अपि दक्षिण पूर्व एशिया देशीय महतीनां संस्कृतीनां आधारस्तंभ स्वरूपमस्ति। ये देशाः सर्वदैव भारतेन सह सहयोगात्मक दृशा तत्परतायुताः मैत्रीभाव संयुताः वर्तन्ते।